श्रीरङ्गगद्यम्। चिदचित्परतत्त्वानां तत्त्वयाथार्थ्यवेदिने रामानुजाय मुनये नमो मम गरीयसे। स्वाधीनत्रिविधचेतनाचेतनस्वरूपस्थितिप्रवृत्तिभेदम् स्वाधीनत्रिविधचेतनाचेतनस्वरूपस्थितिप्रवृत्तिभेदम् क्लेशकर्माद्यशेषदोषासंस्पृष्टम् स्वाभाविकानवधिकातिशयज्ञानबलैश्वर्य वीर्यशक्तितेजःसौशील्यवात्सल्यमार्दव आर्जव सौहार्दसाम्यकारुण्यमाधुर्य।